मे महश्च मे संविश्च मे ज्ञात्रञ्च मे सूश्च मे प्रसोश्च मे सीदञ्च मे रयश्च मातञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयश्च मे दीवादुश्च मे दीर्घायुक्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूदाच मे सुदिनञ्च मे ओम नमो भगवते रुद्राय ओम चण्डीश्वराय नमः निर्माल्यं विसृज्य ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवभूतो दैशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या दैशशिवतमा शिवं भगवते नमः शिवे नमजसा त्वाग्रेशास्यावधामसि सर्वविद्यगदयक्ष्मको समनासदो अध्यबोधते भक्ता प्रथमो देव्या विलगो अहेगस्य सर्वाञ्जं भयं सर्वास्य यातु धान्यः भव्यस्ताम्रो अरुणबुधपप्रुस्सु मङ्गलः ये देवागो रुद्रा अविलो दिक्षश्रुताः सहस्रतो वैषा कुम्भेण ईमहे वसस्पति नीलग्रीवो विलोहितः उदैनं गोपादृशन्न दहार्यः विश्वा भूतानि सदृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधोये अस्य तत्त्वानो हन्देभ्यो करन्नमः प्रमुञ्च धन्वनस्तवभयोरात्मयोर्याम् यास्य देहस्तैषवः परादापगमो वप भवदत्यतमस्तको सहस्राक्षरेषु ते विधेयधल्यानां मुगा शिवो नः सुमनाभवा विद्यन्दनः कवर्दिनो विसर्यो भानवागुम्भुता अनेजन्नस्येषमापुरस्य निजङ्गतिः हेतुर्वेदुष्टमहस्ते भवोदवेधनः अयास्मान् विश्वलक्ष्मयक्ष्मया परिभुजा नमस्ते अश्वायुधाय नाथराय कृष्णवे उपाभ्यामुदते नमो बाहुभ्यान्तवदन्मने तन्मनो हेतिरस्मामृणक्त विश्वतः अतो वैरुदसवारे अस्मिन्नेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय दुरान्तकाय त्रिकाय वराय कामाय रुद्राय नीलकण्ठाय मृत्युञ्जयाय परमेश्वराय अनादिवाय श्रीमन्महादेवाय नमो निरञ्जवाहवे सेनान्ये दिशाञ्जवदये नमो नो वृक्षेभ्यो हरिकेशेभ्यः पशूनां वदये नमो नमः सस्मिञ्जराय त्वदेवदेवतीनां वदये नमो नमो बभ्रजाय विव्याजिनेन्द्राणां वदये नमो नमो हरिकेशाय विवेदिने वृष्टानां वदये नमो नमो भवस्य हेकेशरदां वदये नमो नमो रुद्राय स्वामिने क्षेत्राणां वदये नमो नमः सूराय हन्त्याय वनानां वदये नमो नमः रोहिणाय स्वपदये वृक्षाणां वदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां वदये नमो नमः भुवन्तये वाणिवस्सुताय औषधीनां वदये नमो नमः उच्चे घोषाय कन्दये वदीनां कृष्णवीथाय धात्रे कृष्णां वदये नमः वदये नमो नमः सतुवादिनि सङ्गिने वेदानां वदये नमो नमः जङ्गिनाय वदये नमो नमः वन्दिने परिवन्दिने सायुधां वदये नमो नमः हे रमे वन्दनानां वदये नमो नमः शिवाविभ्यो सत्संवत्सरां वदये नमो नमः शिवक्षमाणकन्यरभ्यो वदये नमो नमः ऊटीनते गिरिजानां वदये नमो नमः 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 आदीनेभ्यश्च यानेभ्यश्च वो नमो नमः समभ्यो नामभ्यश्च वो नमो नमः शिष्टभ्यो धामभ्यश्च वो नमो नमः समाभ्यः समावलिभ्यश्च वो नमो नमः अश्वेभ्यो अश्ववलिभ्यश्च वो नमः
नमः व्याधिनेभ्यो विद्यन्तेभ्यश्च वो नमो नमः गणाभ्यश्च हरेभ्यश्च वो नमो नमः विश्वेभ्यो वृषभदेभ्यश्च वो नमो नमो राजेभ्यो राजपदेभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महत्यक्षुल्लकेभ्यश्च वो नमो नमो देवेभ्यश्च वो नमो नमो देवेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यश्च सङ्ग्रहेतृभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो नादेभ्यश्च वो नमो नमः ईशभृभ्यो धन्वभृभ्यश्च वो नमो नमः मृगयभ्यश्च निभ्यश्च वो नमो नमः सभ्यस्तपदेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च गणपतये नमो नीलग्रीवाय च नीलकण्ठाय च नमः सपत्नी नभ्योत्तमेनाय च नमः सहस्राय च नमो गीताय च नीलकण्ठाय च नमो वीरस्ताय च नीलपतये नमो रक्ताय च वामनाय च नमो भवाय नवनीये च नमो रुद्राय च रुद्राय च श्रीक्रियाय च श्रीप्राय नमः ऊर्जाय नमः स्वज्ञाय नमः स्वरस्याय श्रीज्ञाय नमो श्रेष्ठाय च निष्ठाय नमः पूर्वजाय नारदाय नमो वज्रमाय कन्याय च रुद्रियाय नमः सोभ्याय च वृद्धिर्याय नमो याम्याय च क्षेम्याय नमः पूर्वजाय च कल्याय नमः श्लोक्याय च अवधान्याय नमो वन्याय च दक्षाय च नमः श्रवाय च प्रतिश्रवाय नमः आशुसेनाय च आशुसेनाय च सुरधाय च नमः शोराय च पविन्दते च नमो बलमिने च वरोचने च नमो बिल्विने च कवचने च नमः श्रुताय च नलेनाय च नमो दुन्दव्याय च हरण्याय नमो कृष्णवे च प्रभुदाय नमो दोदाय च प्रहिताय नमो शङ्गिने शेषपदे नमः शेषे च वेदायुधने च नमः स्वायुधाय च सिंहने च नमः स्तुत्याय च पत्याय नमः कार्त्याय च देव्याय नमः सोज्याय च नरस्याय च नमो नाद्याय च वैनन्दाय च कूप्याय च वट्याय नमो वैशाय च परिशाय च नमः मेघ्याय च विद्युत्याय नमः ईन्द्रियाय च सप्याय नमो वात्याय च रेश्म्याय नमः वास्तव्याय च वासुवाय च सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः सिंहाय च वसुपतये च नमो उग्राय च भीमाय च नमो अग्नेवलाय च नमो देवताय च नमो हनीयते च नमो वृक्षेभ्यो हरिकेनेभ्यो नमः साराय नमः शम्भवे नमः योभवे च नमः शङ्कराय च यस्कराय च नमः शिवाय च शिवतराय च अस्तीर्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आदार्याय च राज्याय च नमः शिष्याय च हेन्याय च नमः शिखज्ञाय च प्रवाह्याय च नमः हिरण्याय च प्रवद्याय च नमः किरोन्दराय च क्षयनाय च नमः कवर्धिने च पुलस्तये च नमो गोष्ठ्याय च कृष्णाय च नमः स्तुल्याय च हेत्याय च नमः कार्याय च परेष्ठाय च नमो हरय्याय च निवेष्ट्याय च नमः पागुंसव्याय च दस्याय नमः शिष्याय च हर्याय च नमो लोभ्याय च लभ्याय च नमः पूर्ण्याय च पूर्ण्याय च नमः पर्णाय च वर्णहित्याय च नमो भगवानाय च विघ्नदे च नमः आकिलदे च प्रकिलदे च नमो भक्तिलकेभ्यो देवान् आभूतयेभ्यो नमः विक्षीणकेभ्यो नमो विष्णुमत्येभ्यो नमः नीलहरेभ्यो नमः नीलवत्येभ्यः द्रावेन्द्रस्पदे दरिद्रं नीललोहिता येषां पुरुषाणां येषां पशूनां रोमो किञ्चनामवतो यादे रुद्र शिवानो शिवा विश्वाः वेदते शिवा रुद्रस्य वेदते दयानो मृणलीवते इमागुं रुद्राय कवसे कवर्तिने क्षयद्वीराय प्रपरामहे वदम् ध्यानस्य वदस्ते वदे जलस्पदे विश्वमृतसङ्ग्रामे अस्मिन्ननादनो रुणानो रुद्रोदनो मयस्कृते क्षयद्वीराय नमसा विधेमते यस्यञ्जयो समलाये Namo
అంజంతే అస్మిన్ పరిణోద్రస్య హేతుర్వరిత్వేదస్య దుర్మతిరకాయో అవస్థిరా భగవత్యస్వమేర్వస్వగాయలయాయ మృళయా నీడు శివోణ సువనాభవ పరమే రుచాయుధందిరాయ కృత్యమసార ఆదర వినాగం విప్రదాగహి వివిధ విలోహిత నమస్తే అస్తు భగవః యాస్తే సహస్రగుణేనయో నమస్మిన్యువ బంధులాః సహస్రాణి సహస్రబాహో సమహేదయః తాదామీయానో భగవత్పరాదీనామకాకృతి సహస్రాణి సహస్రయోయే రుద్రాది భూమ్యాం తేజానూనాశ్రయోజనే వదన్మాని జన్మతి అస్మిన్ మధ్యర్ణవేంతరిక్షే భవాని నీలగ్రీవాశ్రీగంధాసర్వాదక్షమాచరాः నీలగ్రీవాశ్రీగంధారిగో రుద్రావగశ్రుతాः ये पिंजरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विजगालक्कवर्तिनः ये अन्ये जविद्यन्तिवाप्ते सहस्रमयदं बाधामृत्यो मर्याय हङ्गवे तान् यज्ञस्य मायया सर्वान् वयदामहे मृत्यवे स्वाहा प्राणानां गन्धिर्रुद्रो वा विधान्तकः येनान्येनाप्याय स्वाहा नमो रुद्राय विष्णवे वसुपतये मृत्युर्मे पाहि शिवोम् विष्णु सजोषसे मावर्धन्तु वाङ्गिरः जन्मैर्वाजे विरागम् वायुस्य मे प्रथमस्य मे प्रयतिश्च मे प्रयतिश्च मे धीरश्च मे क्रतुश्च मे परश्च मे श्लोकस्य मे श्रावस्य मे ऋतस्य मे ज्योतिश्च मे सुखस्य मे प्राणस्य मे पानः च मे ज्ञानस्य मे रुश्च मे चित्तं च महानीकं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षस्य मे मदं च महोयस्य मे सहस्रमायुष्य मे जराज महात्मा च मे तनोश्च मे धर्म च मे वर्म च मे गानि च मे सानि च मे परोगुं च मे शरीराणि च मे ज्येष्ठं च महाधिपत्यं च मे मन्युश्च मे भावश्च मे मश्च मे मश्च मे देवा च मे महिमा च मे परिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रावूया च मे वृद्धं च मे वृद्धिश्च मे शक्तिं च मे सत्ता च मे जगश्च मे धनं च मे वशश्च मे गृहश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सोक्तं च मे कृतं च मे वित्तं च मे वेद्यं च आपोहिष्टामयो भवस्तानवोर्धेन दादना महेरणाय यक्षते यो वश्वतवोर्धस्पस्य वाजयते अनः उददेव मातरः तस्मारङ्गमामो यक्षयाय जन्मना आपो जनयथा जनः क्षीरेण स्नपयामि ॐ तदिक्रावर्णो अकारशं विष्णोरस्य वाजिनः स्नपयामि
भूततमनाय नमो नमोन्मनाय नमः स्नापयामि आपोहिष्ठामयो भवस्तानवोर्जे ददातना महेरणाय यक्षते यो वः शिवतमो रथस्पस्य वादयतीरनः उदतीरिव मातरः तस्मादङ्गमावो यस्य क्षयाय जन्मदा आपोजनयदानः स्नानानन्तरं शुद्धोदकेन स्नानं समर्पयामि ॐ शुक्रमसिज्योतिरसिधे स्नापयामि ॐ आपोहिष्ठामयो भवस्तानवोर्जे दधातना महेरणाय यक्षते यो वः शिवतमो रथस्पस्य वादयतीरनः उदतीरिव मातरः तस्मादङ्गमावो यस्य क्षयाय जन्मदा आपोजनयदानः स्नानानन्तरं शुद्धोदकेन स्नानं समर्पयामि ॐ मधुमादारुदाय मनुष्यरन्ति सिन्धवः आद्वीन संजोधली शिवतमोरथस्तस्य बाधयते नः आरङ्गमामवो यस्य क्षयाय जन्मदा आपोषणयदानः मधुना स्नानानन्तरं शुद्धोदकेन स्नानं समर्पयामि ॐ स्वादुः पवस्वदिव्याय जन्मने स्वादुरिन्द्राय सुहमेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये अस्तु तदा शिवो स्नापयामि आपोहिष्ठामयो भवस्तानवोर्जे दधातना महेरणाय दक्षते यो वः शिवतमो रथस्य भाजयते हनः उदतीरिव मातरः अरङ्गमामवो यस्य क्षयाय जन्मधा आपोजनयदानः स्नानानन्तरं शुद्धोदकेन स्नानं समर्पयामि ॐ याः फलिनीर्या अबलाः पुष्पायाश्च पुष्पिनीः बृहस्पति प्रदोतास्तानो मञ्जन्त्वगो असः स्नापयामि ॐ याः फलिनीर्या अबलाः पुष्पायाश्च पुष्पिनीः सुष्ठुवागुंसस्तनोभिः यदेवदेव यतं यतायुः कपिनः पूजाविश्ववेदाः कपिनः बृहस्पतिर्ददातु नमस्ते देवायो तमेव प्रत्यक्षं ब्रह्मादि तमेव प्रत्यक्षं ब्रह्म वदिष्यामि अग्निं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु महानाम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः नमो वाचे याजो दिदाय जानदितो तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमो मनुष्येभ्यो मन्त्रकृष्य मन्त्रपदेभ्यो मामामृषयो मन्त्रकृतो मन्त्रो भूयात्ममास्तु
अंतरिक्षं मे अन्यावादवदान्यो वादयद्रमः यतो वादते गृहे वेदस्य निर्देशनः ततो नो वेदिति ततो नो देहि भेषजं ततो नो महावादभेषजं भूर्मयो भूर्णो भवे प्रणयोगं विदारिजतो ంతరం अंतरिक्षं शान्तं तद्वायुना शान्तं तन्मे शान्तं रुद्रगुं गमयतु शान्ता सादित्येन शान्ता मे शान्ता सुदगुं गमयतु शान्तिरन्तरिक्षं शान्तिर्द्यौ शान्तिर्दिशः शान्तिरवान्तरः दिशा शान्तिरग्निः ब्रह्मण आवपनमसिधारितेयं पृथिवी ब्रह्मण महीधारितमेनेन महदन्तरिक्षं दिवन्दाधार पृथिवीगुं देवां यदहं वेदमदहं धारयामि मामद्वेदोऽधि विश्वसतो मेधामनीषे माविहताको समीची रोदस्यों नमः शिवाय सत्यप्रभवे शिवाय ईशानमूर्धाय तत्पुरुषवक्त्राय अघोरहृदयाय वामदेवगुप्ताय सत्योजातमूर्तये ॐ नमो नमः विद्यादिगुप्ताय अनिधनाय सर्वविद्याधिपाय सर्वयोगाधिगताय ज्योतिरूपाय परमेश्वरप्रभराय वो अचेतनाचेतन व्योमव्यापिन् अरूपिन् प्रथम तेजस्तेजः ज्योतिर्ज्योतिः अरूप अनाग्ने अधूमा अभस्म अनादि नाना धू ॐ भुवः ॐ स्वः ॐ महः अनिधन निधनोद्भव शिव सर्व परमात्मने महेश्वर महादेव सद्भावेश्वर महातेजः योगाधिपतये प्रथम सर्वधर्म भुव भवनोद्भव सर्वभूतसुखप्रद सर्वधान्यघट
సాక్షిన్ సాక్షిన్ గురు గురు పదంగ పదంగ పింగ పింగ జ్ఞాన జ్ఞాన శబ్ద శబ్ద సూక్ష్మ సూక్ష్మ శివ సర్వ సర్వద ఓం నమో నమః ఓం నమః శివాయ ఓం నమో నమః ఓం వ్యాపినే దివ్యాంతరిక్ష రూపాయ సర్వవ్యాపినే ఓం నమః శివాయ మహాదేవాయ పదపదాయ సర్వవిఘ్న వినాశనాయ రౌద్రరూపాయ ఋగ్విస్సామ ధర్మేంద్రియాయ అనంతాయ అనాథాయ అనాశ్రితాయ ధ్రువాయ శాశ్వతాయ యోగపీఠ సంస్థితాయ నిత్యయోగినే ధ్యానహారాయ ఆధారధేయాయ ఈశానపుత్రాయ ఈశానజగత్పదయే శివాయ తత్పురుషవక్త్రాయ అఘోరహృదయాయ వామదేవగుహ్యాయ సత్యోజాతమూర్తయే గుహ్యాదిగుహ్యాయ గోత్రే అనిధనాయ సర్వయోగాధిపతయే సర్వవిద్యాధిరూపాయ జ్యోతిరూపాయ పరమేశ్వరపరాయ అచేతనాచేతనాయ వ్యోమవ్యాపిన్ ప్రథమ తేజస్తేజ జ్యోతి జ్యోతిరూప అనే అగ్నే అధు అవధూమ అభస్మ అనాదేనాదే నానా ధూ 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 ఓం భూః ఓం భువః ఓం శువః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం అనేకానేక అనిధనానిధనోద్భవ శివ సర్వ సదాశివ యోగాధిపతయే ముంత ముంత ప్రథమ భవ భవ భావనాద్భూత భవనాద్భవ సర్వభూత సుఖప్రద సర్వసాన్నిధ్యకర బ్రహ్మా విష్ణురుద్ర పరమ అనర్చిత సంస్తుత పూర్వస్థిత సాక్షిన్ తురు పదంగ పింగ జ్ఞాన శబ్ద సూక్ష్మ శివ సత్య సదాశివ ఓం నమో నమః ఓం క్లీం శ్రీం ఓం హ్లీం గ్లీం ఫడబడు ఓం హాం ఓం హ్రీం హ్రీం హ్రూం ఓం హ్రూం నమః ఓం ఆం ఈం ఊం వ్యోమవ్యాపినే ఓం యాం రాం లాం వాం గాం శాం సాం హాం లాం క్షాం క్షీం క్షూం క్షైం క్షౌం క్షః ఓం ప్రశాంతపదయే ఓం హ్రీం స్ఫుర ఘోర తను రూప జడ ప్రజడ కహ వందయ ఘాతయ అఘోరాశ్రాయ నమః ఓం నమో హిరణ్యవాహవే హిరణ్యవర్ణాయ హిరణ్యరూపాయ హిరణ్యవదయే అంబికాపదయే ఉమాపదయే భగవతయే నమో నమః भस्माभिषेको अस्तु भक्त्याभिषेको अस्तु सत्याभिषेको अस्तु पंचामृताभिषेको अस्तु डी ऑप्शन है ना